सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः उषन्हवै वाजश्रवसः सर्ववेदसंददौ तस्य ह नचिकेता नाम पुत्र आस तघुंघकुमारघुं सन्तं दक्षिणासु नीयमानासु श्रद्धाविवेश सो मन्यत पीतोदका जग्दतृणाः दुग्धदोहानिरिन्द्रियाः अनन्दानामते लोकाः तान् स गच्छति ता ददत् सहोवाच पितरम् ततः कस्मै मां दास्यसीति द्वितीयं तृतीयं दहुं होवाच मृत्यवे त्वा ददामीति बहूनामेमि प्रथमः बहूनामेमि मध्यमः यघुस्विध्यमस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मर्त्यः पच्यते सस्यमिवा जायते पुनः वैश्वानरः प्रविशति अतिथिर्ब्राह्मणो गृहान् तस्यैतागुं शान्तिं कुर्वन्ति हरवैव स्वतोदकम् आशा प्रतीक्षे संगतघुं सूनृतां च इष्टापूर्ते पुत्रपशुकश्च सर्वान् एतद्वृङ्क्ते पुरुषस्याल्पमेधसः यस्यानश्नन् वसति ब्राह्मणो गृहे तिस्रो रात्रिर्यदवात्सीर्गृहे मे अनश्नन् ब्रह्मन्नतिथिर्नमस्यः नमस्तेऽस्तु ब्रह्मन् स्वस्ति मे अस्तु तस्मात्प्रतित्रीन् वरान् वृणीष्व शान्तसङ्कल्पः सुमना यथा स्यात् भीतमन्योर्गौतमो माभिमृत्यो त्वत्प्रसृष्टम् माभिवदेत् प्रतीतः एतत्त्रयाणाम् प्रथमम् वरम् वृणे यथा पुरस्ताद्भविता प्रतीतः औदालकिरारुणिर्मत्प्रसृष्टः सुखघुं रात्री शयिता वीतमन्युः त्वाम् ददृशिवान् मृत्युमुखात् प्रमुक्तम् स्वर्गे लोके न भयम् किञ्चनास्ति न तत्र त्वम् न जरया बिभेति उभे तीर्त्वा अशनाया पिपासे शोकातिगो मोदते स्वर्गलोके सत्त्वमग्निघुं स्वर्ग्यमध्येषि मृत्यो प्रब्रूहि त्वघुं श्रद्धधानाय मह्यम् स्वर्गलोका अमृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण प्रते ब्रवीमि तदु मे निबोध स्वर्ग्यमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमथो प्रतिष्ठाम् विद्धि त्वमेतम् निहितम् गुहायाम् लोकादिमग्निम् तमुवाच तस्मै या इष्टका यावतीर्वा यथा वा स चापि तत्प्रत्यवदद्यतोक्तम् अतास्य मृत्युः पुनरेवाहतुष्टः तमब्रवीत् प्रीयमानो महात्मा वरं तवेहाद्य ददामि भूयः तवैव नाम्ना भवितायमग्निः शृङ्कां चे मामनेकरूपां गृहाण तृणाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्मकृत्तरति जन्म मृत्यु ब्रह्मयज्ञं देवमीढ्यं विदित्वा
निचाये मागुं शान्तिमत्यन्तमेति तृणाचिकेतस्त्रयमेतत् विदित्वा ययेवं विद्वागुश्चिनुते नाचिकेतम् समृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके एष तेऽग्निर्नचिकेतस्वर्ग्यः यमवृणीथा द्वितीयेन वरेण एतमग्निं तवैव प्रवक्ष्यन्ति जना सह तृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येकेनायमस्तीति चैके एतद्विद्यामनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोत्सीरतिमासृजैनम् देवैरत्रापि विचिकित्सितं किल त्वं च मृत्यो यन्न सुविज्ञेयमाथ वक्ता चास्य त्वादृगण्यो न लभ्यः नान्यो वरस्तुल्य एतस्य कश्चित् शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्ति हिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीवशरदो यावदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकां च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि ये ये कामा दुर्लभामर्त्यलोके सर्वान् कामागुच्छन्दतः प्रार्थयस्व इमा रामाः सरथाः सतूर्याः न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्थाभिः परिचारयस्व नचिकेतो मरणं मानुप्राक्षीः शोभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जनयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाहास्तव नृत्यगीते न वित्तेन तर्पणीयो मनुष्यः लप्स्यामहे वित्तमद्राक्ष्मचेत्वा जीविष्यामो यावदीशिष्यसि त्वं वरस्तु मे वरणीयस्स एव अजीर्यतामृतानामुपेत्य जीर्यन्मर्त्यक्वदस्तः प्रजानन् अभिध्यायन् वर्णरतिप्रमोदान् अतिदीर्घे जीविते कोरमेत यस्मिन्निदं विचिकित्सन्ति मृत्यो यत्साम्पराये महति रोगिणस्तत् योऽयं वरो गूढमनुप्रविष्टः नान्यं तस्मान्नचिकेता वृणीते इति प्रथमे अध्याये प्रथमावल्ली समाप्तम् ॐ